विष्णु सजोषसे मा वर्तन्तु वाङ्गिरः जुम्नैर्वाजे विरागतं वादश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे कृतिश्च मे द्युतिश्च मे कृतश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुच्च मे चित्तञ्च म आदितञ्च मे वाक्च मे मनुश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओदश्च मे सहश्च मे आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठं च माधिपत्यं च मे मन्युश्च मे भामश्च मे मच्च मे अम्भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे रुद्रं च मे रुद्रश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्रिशिश्च मे क्रीडा च मे मोदश्च मे जातं च मे धनिष्यमानं च मे सुक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपदं च मरुद्धं च मरुद्धे च मे सत्यं च मे सत्य